दशकम् 26 गजेन्द्रमोक्षम्। इन्द्रद्युम्नः पाण्ड्यगण्डाधिराजः त्वद्भक्तात्मा चन्द्रनादौ कदाचित् त्वल्सेवायामग्नधीरानुलोके नैवागस्त्यं प्राप्यवादित्यकामम्। कुम्भोद्बोधिः संवृतक्रोधभारः सप्तात्मात्रं हस्तिभूयं भजेति सप्त्वादेनं प्रत्यगात्सोऽभिलेपे हस्तीन्द्रत्वं तस्मृति भक्तिधन्यं दुग्धाम्बोधेर्मध्यभागी त्रिकूटे क्रीडन्ते यूदवोऽयं वशाभिः सर्वाञ्जलो नत्यवर्तिष्ठशक्त्या तद्भक्तानां कुत्रनोत्कर्षलाभः स्वेन स्तेम्ना दिव्यते तत्त्वशक्त्या सोऽयं गेदानः प्रजानन् कदाचित् शैलप्रान्ते धर्मदाण्डस्वरस्यां यूते सार्धं दल्प्रणुन्नो विरेमे कुहुस्तावत्केवलस्याभिशापाते ग्राहीभूत सज्जले वर्तमानः जग्राहेणं हस्तिनं पाददेशे शान्त्यक्तं श्रान्तिरोधि स्वगानां त्वल्सेवाया वैभवातुं निरोधं रुद्यन्तं तं वल्सराणां सहस्रम् प्राप्ते काले त्वत्पदैकाग्रसिद्ध्यैः नक्राक्रान्तं हस्तिवर्ग्यं यदा त्वम् आर्तिवज्ञप्राज्ञनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रश्रेष्ठं सोऽन्वगादितरात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्वं ब्रह्मेराजैनागमित्यप्रयाजे सर्वात्मा त्वं भूरि कारुण्यवेगादे तात्यारूढा प्रेक्षितो भूपुरस्तात् हस्तीन्द्रत्वं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्ग्यं ददारीः गन्धर्वेऽस्मिन् मुक्तशापेतकस्ति तल्सारोप्यं प्राप्यते दीप्यते स्म एतद्वृत्तं त्वां च मां च प्रवेशो गायेशोऽयं भूयसे श्रेयसे स्यात् इत्युक्तेनं तेन सार्धं गतस्त्वं जिष्णुं विष्णो पाहि पातालयेश नारायण अखिल गुरो भगवन् नमस्ते नारायण अखिल गुरो भगवन् नमस्ते नारायण अखिल गुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय।